ॐ नमो भगवते वासुदेवाय हन्वन्दरये अमृतकलशहस्ताय सर्वामय विनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः ॐ नमो भगवते वासुदेवाय हन्वन्दरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः ॐ नमो भगवदेवासुदेवाय हन्वन्दरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः ॐ नमो भगवदेवासुदेवाय हन्वन्दरये अमृतकलशहस्ताय य त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः ॐ नमो भगवदेवासुदेवाय धन्वन्दरेय मृदकलशहस्ताय विनाशनाय त्रैलोक्यनाथाय श्रीमहा ॐ नमो भगवते वासुदेवाय हन्वन्दरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः ॐ नमो भगवते वासुदेवाय हन्वन्दरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः नमो भगवदे वासुदेवाय कन्वन्दरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः ॐ नमो भगवदे वासुदेवाय कन्वन्दरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः ॐ नमो भगवते भगवदेवासुदेवाय हन्वन्दरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः ॐ नमो भगवते भगवदेवासुदेवाय हन्वन्दरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः श्रीमहाविष्णवे नमः श्रीमहाविष्णवे नमः